शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयांसम् पांसुं तव चरणपङ्केरुहभवम् विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं सौरि कथमपि सहस्रेण शिरसां हरः संक्षुज्यैनं भजति भसितोद्धूलनविधिम् अविद्यानामन्तस्थिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिचरी दरिद्राणां चिन्तामणिगुणनिका जन्म जलधौनिमग्नानां दंष्ट्रामुररिपुवराहस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवरा भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणा वेवनिपुनौ हरिस्त्वामाराध्यप्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्ये न वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविसिकाः वसन्तः सामन्तो मलयमरुदायोधनरधः तथाप्येक सर्वं हिमगिरिसुते कामपि कृपां हपाङ्गा ते लब्ध्वा जगदिदमनङ्गो विजयते मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पासं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहोपुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्ता शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसि सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ती पुनरपि रसां नायमः सः अवाप्यस्त्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः मूला प्रकृतिभिः चतुश्चत्वारिंशद्वसुदलकलाश्रत्रिवलया त्रिरेखाभिस्साधं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तु हि न गिरिकन्ये तुलयितुम्

सिचयाह, हठात्कृत्यत्काञ्चो विगलितदुकूलायुवतयः क्षितौ षट्पञ्चासद्विसमधिकपञ्चासदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चासदनिले दिवि द्विषट्त्रिंशन्मनसि मयूखास्तेषामप्युपरि तव पादाम्भुजयुगं सरज्जोत्स्नाशुद्धां शिशियुतजटाजूटमकुटां वरत्रासत्राणस्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदति सतां रञ्जनममी सवित्रीभिर्वाचां शिशिमणिशिलाभङ्गरुचिभिः वचिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीमरुणि मनिमग्नां स्मरति यः भवन्त्यस्य त्रस्य ध्वनहरिणशालीनयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः <tripti> मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तततो हरार्धं ध्यायेद्यो हरमहिषिते ससद्यः संक्षोभं नयति वनिता इत्यतिलघु भ्रमयति रवीन्दुस्तनयुगं किरन्तीमङ्गेभ्यः किरणनि कुरुं वामृतरसं हृदित्वा मा धत्ते हि मकरशिलामूर्तिमिवयः ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनसि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन वा मनसा शरीरार्धं शम्भोरपरमपि शङ्खे हृतमभूत् यदेतद्वद्रूपं सकलमरुनाभं स्त्रिनयनं कुचाभ्यामानं ब्रंकुटिलशिचूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्ने तत्स्वमपि वपुरी सस्तिरयति सदा पूर्वस्सर्वं तदितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत्पूजा पूजा, पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्ये ते स समकुटाः विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना

कराळं यक्ष्मेळं कबलितवतः का कालकलना न शम्भोस्तन्मूलं तव महिमा, किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्कलसिजहिजं भारिमकुटं प्रणम्रे श्वेते भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतु महासंवर्ताग् नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तःप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदितं शिवशक्तिः कामक्षितिरधरविसीतकिरणः स्मरो हंसस्य क्रस्तदनु च परामारहरयः अमीहृल्लेकाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननिनामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः सेवाग्नौ जुह्वन्त सुरभिघृतधाराहुति शरीरं त्वं शम्भोऽसि सिमिहिरवक्षोरुहयुगं से तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन भिभृशे

शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्या शरणे विधूतान्तर्ध्वान्ता विलसति च कोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महता मानसचरं यदालापादष्टादश परिणतिः यथा दत्ते तव निरतम् तमीडे संवर्तं जननि महतीं तां समयां यदा लोके दहति महति क्रोधकलिते दयाध्राया दृष्टिशिशिरमुपचारं रचयति तटित्वन्तं शक्त्यातिमिरपरिपन्थि स्फुरणया स्फुरन्नारत्नाभरणपरिणध्येन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमः उभाभ्यामे उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां यज्ञे जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीदे यच्छायाचूरणसबलं चन्द्रसकलं धनुःसौ नासीरं किमिति न निबध्नातिधिषणाम् ధునోతు ధ్వాం నస్తుళతదలిందీవరవనం ఘనస్నిగ్ధం శ్లిక్ష్ణం చికూర నికుబం తవ శివే యౌరభ్యం సహజముపలబ్ధుం సుమనసో వసన్యస్మన్యే వలమధన వాట విటపేమం నవ వదన సౌందర్యలహరీ ಪರಿವಾಹ ಸೋತಸರಣಿರಿವಸೀಮಂತಸರಣಿ ವಹಂತಿ ಸಿಂದೂರಂ ಪ್ರಬಲ ಕವರೀ ಭಾರತಿರ ದ್ವಿಷಾ ಬೃಂದೈರ್ಬಂಧೀಕೃತ ನವೀನಾಕಿರಣಂ ಅರಾಳ ಸ್ವಾಭಾವ್ಯಾಳಿಕಲಭಸ್ರೀವಿರಲಕೈ परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्यं द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटकठितं चन्द्रसकलम् विपर्यासन्यासादुभयमपि सम्भूय च मिदः सुधाले पश्यूतिः परिणमति राकाहि मकरः भ्रुवौ भुग्ने किञ्चिद् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहे मां भुजरुचिः समाधत्ते सन्ध्यां दिवस विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिकाः अवन्ति दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसा स्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणं शिवे तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखीषु स्मे राते मयि जननि दृष्टिस्सरुणां गते कर्णाभ्यर्नं गरुतैव पक्ष्माणि दधति पुराम्भे तुश्चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवा कर्णा कृष्ण स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति

त्रयाणां तीर्थानामुपनयसि संवेदमनघं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये राजन्यतनये। जातं जगदिदमशेषं प्रणयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवा पर्णे कर्णे जपनयन पैशून्यचकिताः निलीयन्ते तो ये नियतमनिमेषाः सफलिकाः इयं च श्रीर्बद्धदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिचविघटय्य प्रविशति धृसा द्राघीयस्यादरदलितनीलोत्पलरु च दवीयां सं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हा निर्यता वने वा हर्म्ये वा समकरनिपातो हि मकरः अराळं ते पाळीयुगलमगराजन्यतनये न केषामाधत्ते कुसुमशरको दण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानदिषणां स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मधरधम् यमारुह्यदृह्यत्यवनिरधमर्केन्दुचरणं महावीरो मारः प्रमधवतये सज्जितवते सरस्वत्या सूक्ती अमृतलहरी कौशलहरी पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरणं चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्टयिव ते असौ नासा वंशस्तुहि न गिरिवंशध्वजपटी त्वदीयो फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगणितं बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदतिदन्तच्छदरुचे प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुला मध्यारोढुं कथमिव न लज्जेत कलया स्मितज्जोत्स्नाचालं तव वदन पिबताम् चकोराणामासीदति रसतया चञ्चुजडिमा अतस्ते सीतां सोऽमृतलहरी राम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशिभृशं काञ्चिकधिया अविश्रान्तं रेडनजपा जपा, जपा पुष्पच्छाया तव जयति सा यदग्रासीनाया स्फटिकदृषदच्छ परिणमतिमानिक्यवपुषा। सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्या कवचिभिः निवृत्तैश्चण्डां विशाखेन्द्रोपेन्द्रैः शशि विशदकर्पूरसकलाः विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपञ्चा गायन्ति वि विविधमपदानं पशुपते त्वयारब्धे रब्धे वक्तुं चलितशिरसाधुवचने त्वदीयैर्माधुर्यैरपलपिततन्त्री कलरवां निजां वीणां वाणी निचुलयति चोळेन निभृतम् ಕರಾ ಸ್ಪೃಷ್ಟು ಹಿನ್ನ ಗಿರಿವತ್ಸಲತೆಯ ಗಿರಿ ಸೇನೋದಸ್ತ ಮುಹುರಧರ ಪಾಲಕುಲತೆಯ ಕರಗ್ರಾಹ್ಯ ಶಂಭೋರ್ಮುಖಕುರವೃತ್ತ ಗಿರಿಸುತೆ ಕಥಂಕಾರಂಮಸ್ತವ ಶುಭುಕಮೌಪಮ್ಯರಹಿತ ಭುಜಾಶ್ಲೇಷಾ ನಿತ್ಯರದಯಿ ತುಕವತಿ तव ग्रीवा धत्ते मुखकमलनाळश्रियमियं स्वतश्वेता काला गुरुबहुलजम्भालमलिना मृणालीलालित्यं वहति यदोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुने विवाहव्यानद्धप्रगुणगुणसङ्ख्याप्रतिभुवः विराजन्ते नानाविधमधुरयागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमानयिव ते मृणाली मृद्वीनां तव भुजलतानां च तसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् चतुर्णां शेषाणां सममभयहस्तार्पण धिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मीचरणतललाक्षारसचनम् समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रश्नुतमुखं यदा लोक्याशङ्काकुलितहृदयो हासजनकः हा। स्वकुम्भौ हेरम्बः हा रम्भः परिमृशति हस्ते न झटिति अमूते कुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदिदवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदन क्रौञ्चदलनौ वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो भोगो बिम्बादररुचिभिरन्तः बलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारपरिवहति सारस्वतमिव दयावत्या दत्तं द्रविडसिसुरास्वाद्यतवयत् कवीनां प्रौढानामजनिकमनीय कवयितां हरक्रोधज्वाला वलिभिरवलीढेन वपुषा गभीरे तेनाभीसरसि कृतसङ्गो मनसि जहा समुत्तस्तौ तस्मादचलतनये धूमलतिका ಜನಸ್ತಾನೀತೆ ತವ ಜನಿಳಿತಿ ಯದೇತತ್ಕಾಳಿಂದೀತನುತರತರಂಗಾಕೃತಿ ಮಧ್ಯೆ ಕಿಂಚಿ ಜನನಿ ತವ ಯಾಧಿ ವಿಮರ್ದೂನ್ಯಂ ಕುಚಕಲಸರಂತರಗತ ತನೂತ ವ್ಯೋಮ ಪ್ರವೀಕುಹರಿ ಸ್ಥಿರೋ ಕಲಾವಾಲಂ ಗಂಗಾವರ್ತನುಕುಳ ರೋಮಿಲತಾ ಕಲಾವಾಲಂಕುಂಡಂ ಕುಮಶ್ರೇಜೋಹುತುಜ ರೇರ್ಲೀಲಗಾರಂ ಕಿ ತವ ನಗಿರಿಸುತೆ ಬಿಲದ್ವಾರ ಸಿದ್ಧೇರ್ಗಿರಿಶನಯನಾಂ ವಿಜಯತೆ निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न ना मन्मूर्ते नारीतिलकशनकैष्टोच्यत इ चिरन्ते मध्यस्य समावस्थास्ते नो भवति कुशलं शैलतनये कुचौ सद्यस्वित्य तटघटितकूर्पासभिधुरौ

अतस्ते विस्तीर्णो गुरुरयमसेषां वसुमतीं नितम्ब स्थगयति लघुत्वं नयति च करीन्द्राणां सुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विभुदकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणसरगर्भौ गिरिसुते निशङ्घौ जङ्घेते विषमविसिको बाढमकृता यदग्रे दृश्यन्ते दशसरफलाः पादयुगणी नखाग्रच्छद्मा न सुरमकुटसा श्रुतीनामूर्धानो दधति यौ शेखरतया ममाप्येतौ मा तस्य रसिदयया देहि चरणौ ययोः पाद्यं पाथः पशुपतिजटाजूटतटिनी ययोर्लाक्षालक्ष्मीहरुणहरिचूडामणिरुचिः नमो वाकं नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसा लक्तकवती असूयत्यत्यन्तं यद विहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमधवैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तसल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीषा नरिपुणाः हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निसायाम् निद्राणां निशिचरमभागे च विसदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनाम् सरोजं त्वत्पादौ जननिजयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिधा यदादायन्यस्तं दृशति दयमानेन मनसा न खैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसतैव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिसमासानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्थभगसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणतां पदन्यासक्रीडापरिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलादाचक्षाणां चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिव स्वच्छच्छाया कपटघटितप्रच्छदपटः त्वदीयानां भासं प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दृशां दोग्धिकुतुकम् अराला केशेषु प्रकृतिसरला मन्दहसिते भाचित्ते दृशतु पलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरीरजनिकरबिम्बं जलमयं कलाभिक्कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्तद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्वच्छरणयो सपर्यामर्यादातरलकरणानाम सुलभा तथा ह्येते नीता सतमखमुखा सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः कळत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्या मासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिषि महिमा विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथयकलितालक्तकरसं पिबेयं विद्याधी तव चरणनिर्णे जनजलं प्रकृत्या मूकानामपि च कविता कारणतया कथा धत्ते वाणीमुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं सिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपसुपासव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधा सूते चन्द्रोपलजलवैरर्घ्यरचनाः स्वकीयैरम्भोभिः सलिलनिधिसौहित्य करणं त्वदीयाभिर्वाग्भिर्स्तव जननिवाचां स्तुतिरियम्